श्री ललिता सहस्रनाम स्तोत्रम् अस्य श्री ललिता सहस्रनाम स्तोत्र महामंत्रस्य वशिन्यादि वाग्देवता ऋषयः अनुष्टुप् छन्दः श्री ललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् मूलप्रकृतिरिति ध्यानम् ऐं अङ्गुष्ठाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौः मध्यमाभ्यां नमः सौः अनामिकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः ऐं करतलकरपृष्ठाभ्यां नमः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै वषट् सौः कवचाय हुं क्लीं नेत्रत्रयाय वौषट् ऐं अस्त्राय फट् भूर्भुवस्सुवरोम् इति दिग्बन्धः श्रीललितामहात्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे श्रीललितासहस्रनामपारायणे विनियोगः ध्यानम् सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौळिस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां पाणिभ्याम् अळिपूर्णरत्नचषकं रक्तोत्फलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृतां मयूकैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम् श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी।